ॐ सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। ॐ सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। ॐ सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। ॐ सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। ॐ सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। ॐ सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने
दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। सूर्यात्मा जगत्तस्तस्युषष्ट आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। सूर्यात्मा जगत्तस्तस्युषष्ट आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। सूर्यात्मा जगत्तस्तस्युषष्ट आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। सूर्यात्मा जगत्तस्तस्युषष्ट आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। सूर्यात्मा जगत्तस्तस्युषष्ट आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्।
जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। ॐ सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्। सूर्यात्मा जगत्तस्तस्युषश्च आदितस्य नमस्कारं ये कुर्वन्ति दिने दिने दीर्घमायुर्बलं वीर्यं व्याधिशोकविनाशनं सूर्यपादोदकं तीर्थ जठरे धारयाम्यहम्।